स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलादरावतंसकं विलासिलोकरक्षकम् अनायकैकनायकं विनाशितेव दैत्यकं नदाशुभाशुनाशकं नमामि तं विनायकं नमामि तं विनायकम् न तेतरादिभीकरं न भोजिताष्टपाशरं नमस्सुरारिनिर्जनं न तारिकापरुद्धरं सुरेश्वरं गिरीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं परात्परं निरन्तरम् समस्तलोकशङ्करं निरसरैरकुञ्जनं दरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्वरं मनस्वरं नमस्कृतं नमस्करोमि वासरं नमस्करोमि वासरम् अकिञ्चनातिमार्जनं चिरन्तनोऽग्रिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वशर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं भजे पुराणवारणम् कान्तकान्तदन्तकान्तमन्तकान्तकाध्वजम् अचिन्तरूपमन्तहीनमन्तरायकन्दनं हृदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण योऽहं प्रलल्पति प्रभासते हृदि स्मरन् गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समाहितायुरश्वभूतिमद्युपैति योजिता समाहितायुरश्वभूतिमभ्युपैति घोषितात्। इति श्री शंकराचार्य विरचित श्री महागणेश पंचरत्न स्तोत्रं संपूर्णम्।